अष्टौ गुणाः पुरुषं दीपयन्ति प्रज्ञा च कौल्यं च दमः श्रुतं च पराक्रमश्च बहुभाषिता च दानं यथाशक्ति कृतज्ञता च सद्गुणयुक्ताः दानशीलाश्च प्रियप्रेक्षकाः स्वागतम् अत्र भवतां समेषां वार्तावल्याः अभिनवे अंके अस्मिन् भवता सानिध्येन मुकुलितः अहं मुकुलः वन्दे सर्वान् प्रज्ञावन्तः कार्तज्ञ गुणयुक्ताः च प्रियदर्शकाः नमस्करोमि अहं दीप्तिः अपि सर्वान् संस्कृतानुरागी दर्शकान् मुकुल अंकस्य प्रारंभे उक्तेन श्लोकेन मनुष्य जीवन लक्ष्यम् अपि अभिज्ञातं न वा सत्यं वयं सर्वदा गुणार्जनाय एव प्रयत्नशीलाः भवामः अत्र तु सरलतया एव गभीरार्थः प्रतिपादितं गतः एते गुणाः एव भवन्ति ननु येषां भावे अभावे हि नरः क्रमशः प्रख्यातिं कुख्यातिं च प्राप्नोति उपसर्ग मात्रेणैव अर्थस्य परिवर्तनं कथं भवितुं शक्नोति एतत्तु भवान् सम्यक् अभिहितवान् किन्तु जीवनस्य प्रत्येकमपि कालखण्डः कथं भवेत् सार्थकः इति प्रबोधयति अद्यतनं सुभाषितम् एतत् आयुरत्यन्त चपलम् मृत्युरेकान्त निष्ठुरः तारुण्यं चाति तरलम् बाल्यं जडतया हृतम् आयु अत्यंत चपल है वह मृत्यु पूर्णतः क्रूर युवावस्था अति चंचल है और बाल्यावस्था अज्ञानता में ही नष्ट हो जाने वाली है अतः जीवन के प्रत्येक कालखंड को सार्थक करते हुए ही व्यतीत किया जाना चाहिए Life is extremely short, while death is cruel. Youth is restless, while childhood is lost in foolishness. Hence, we must spend each phase of our life making it meaningful as much as possible. Samyak abhihitam. Jeevanasya ekaikehi ayushah khande vividhani dayitvani bhavanti yesham samyak nirvahane eva manujah sarvada kriyashilah eva bhavati. वयोनुसारमेव भवति विवेकः अपि नाम स्वमत्यनुसारेण नरः निर्णयं करोति ततः तथैव जीवने आचरति च सत्यं प्रत्येकम् अपि आचरणं तस्य तस्य मानवस्य बौद्धिक विकासस्तरं प्रदर्शयति निश्चयेन अस्माकं प्रवाही वार्ता प्रभागः अपि समाजस्य विविध घटनाः अस्मत् समक्षं प्रस्तुय एतमेव बौद्धिक स्तरं विवर्धयति तर्हि मिलित्वा पश्यामः प्रवाही वार्ताः रूस देशीय सैन्य पर पदक्षेपानन्तरं यूक्रेन देशे स्थिति इतोपि चिन्ताकरी तत्रत्य विविध स्थलेषु विस्फोटकैः क्षेपणीभिः अपि आक्रमणं जातम् क्षेत्रान्तरेषु च रूस देशीय सैन्यबलस्य प्रवेश कारणात् तत्रत्याः सैनिकाः नागरिकाः च मारिताः यूक्रेन देशे रूस देशस्य आक्रमणम् एतत् बहुभिः देशैः यद्यपि विनिन्दितं परं व्लादिमीर पुतिन द्वारा स्पष्टीकृतं यत् यूक्रेन देशे आधिपत्य स्थापनं न हि रूस देशीयमस्ति लक्ष्यम् इति प्रधानमंत्री नरेंद्र मोदी रूस देशस्य राष्ट्रपतिः व्लादिमीर पुतिन च दूरभाषद्वारा यूक्रेन देश सम्बद्धे प्रत्यग्रस्थिति विषये चर्चितवन्तौ प्रधानमन्त्रिणा नाटो इत्येतेन समूहेन सह रूस देशे सम्बन्धं परिष्कर्तुं परस्पर संवाद स्थापनाय रूस देशीय राष्ट्रपतिः परामृष्टः इतोतिरिच्य यूक्रेन देशीय परिस्थितिबद्धानां भारतीयानां सुरक्षा विषयमुद्दिश्य अपि नेतृद्वय मध्ये वार्ता जाता यूक्रेन देशे तत्रत्य परिस्थितिबद्धान् भारतीयान् निष्कासयितुं प्रयासाः तीव्रीभूताः एतस्मिन् क्रमे भारतीय विदेश मन्त्रालयः यूक्रेन देशं निकषा स्थितानां देशानां माध्यमेन भारतीयान् स्वदेशं प्रत्यानेतुं व्यवस्थां करोति तत्रस्थानि भारतीय छात्रान् प्रत्यानेतुं एयर इण्डिया इति विमानसेवा समवायः दिल्लीतः अथ मुम्बईनगरतः च विमानानि प्रेषयति रक्षा मंत्रालय द्वारा ही आयोजितां वित्त संकल्प प्रस्तुते हे पश्चात कालिकीं रक्षायां कार्यान्वयन अपरा आत्मनिर्भरता इत्याख्यान्वितां अध्यंतरजालीय गोष्ठीं प्रधानमंत्री नरेंद्र मोदी संबोधितवान् अत्र प्रधानमंत्री प्रोक्तवान् यत् आत्मनिर्भर भारताभियानम् अधिभारतं निर्माणम् इत्येतद्द्वारा एव देशः रक्षाक्षेत्रे आत्मनिर्भरः भवितुम् अर्हः इति राष्ट्रपतिः रामनाथ कोविन्दः गुवाहाटी स्थिते प्रसिद्धे कामाख्या मन्दिरे सश्रद्धं पूजनं सम्पादितवान् राष्ट्रपतिः तत्र अहोम सेनापतेः लचित बोरफुकनस्य चतुश्शततमीं जन्म जयन्तीमालक्ष्य वर्षावधिं यावत् अनुष्ठीयमानस्य समारोहस्य अपि उद्घाटनं कृतवान्
महाराष्ट्र प्रशासने मंत्री एनसीपी इत्येतत् दलीयः च नेता नवाब मलिकः प्रवर्तन निदेशालयेन अस्ति निगडितः। नवाब मलिकमुद्दिश्य आरोपः अस्ति यत् दाऊद इब्राहिम इत्येतेन सम्बद्धात् जनात् सम्पत्ति क्रयणं तेन कृतमस्ति इति। दिल्ली स्थित बीकानेर हाउस इत्याख्ये ही भवने भारतीय सांस्कृतिक संबंध परिषदा प्रसिद्ध भारतीय शिल्पकाराणां शिल्पकला परा प्रदर्शनी आयोजिता। स्वतंत्रतायाः अमृत महोत्सव सप्ताहमाधृत्य अनुष्ठितस्य आयोजनस्य एतस्य उद्घाटन समारोहे विदेश संस्कृति राज्य मंत्री मीनाक्षी लेखी अपि उपस्थिता आसीत्। अत्र एकादश राज्यानां शिल्पकाराः अपि उपस्थिताः इति विशेषः। प्रवाहयुताः वार्ताः श्रुत्वा मया स्मृतं यद् भारतीयेषु रक्तप्रवाहं संवर्धितवन्तः संवर्धयन्ति च वीरयोद्धारः, तावत् तेषु एव अन्यतमः एकः विराजते, न अन्यः कश्चन अपि तु सनातन संस्कृतेः छत्रभूतः छत्रपतिः शिवाजी महाराजः। शिवाजी वर्यः न केवलं शाश्वतीं भारतीय संस्कृतिं संरक्षितवान्, अपि तु स्ववीरतया सम्पूर्ण भारतवासिनः प्रेरितवान्। भविष्ये अपि एतां प्रेरणां संधारयिष्यन्ति जनाः इति निश्चयेन वक्तुं शक्यते। दर्शकाः तम् एव अतुल्यं सनातन संस्कृति सेवकं प्रबल विवेकिनं हि वीर शिवाजी वर्यं आधृत्य पुनः प्रस्तुमः विशेष प्रतिवेदनम् एतत्। ररक्ष वेदान् अखिलोत्तरापथे चकास्तिकान्त्या विजयी नृपः कलौ निहत्य दुष्टान् निगमांश्च वर्चसा शिवो हयग्रीव इवो जहारः। भारतस्य दिव्यसूनोः गाथाख्यापकः दिव्यसानुकृतश्लोकोऽयं ख्यापयति शिवाजी संसारितां सनातनीं दिव्यताम्। येन रक्षितासीत् सप्तदश शताब्द्यां सनातनी तात्कालिकी च संस्कृतिः, असौ प्रोच्यते सुनियोजित मन्त्रतोऽपि अधिकः इव एव स्वयं अभिमन्त्रितः महान् नृपतिः छत्रपतिः। असौ तात्कालिकः एकाधिपतिः सनातन धर्मं संरक्षितुं शस्त्र शास्त्र समन्वय पूर्वकं स्वयं छत्रत्वं चारोपयन् प्रकीर्तितो भूतः छत्रपति शिवाजी महाराज रूपेण। तेन तात्कालिक्याः प्राशासनिक भारसी भाषायाः प्रबलेऽपि प्रभावकाले संस्कृत विदुषा रघुनाथ हनुमन्ते इत्येतेन विनिर्मितः राजव्यवहारकोशः आसीत् स्वीये सकलेऽपि साम्राज्ये सुप्रयुक्तः सुप्रयोजितश्चापि। अतएव पंत प्रधान अमात्य सचिव मंत्री सेनापते सुमंत न्यायाधीश पंडित रावदानाध्यक्ष इत्येतानि आसन् संस्कृत प्रभावितानि नामानि फारसी भाषिक शब्दस्थाने तेन प्रचालितानि यानि अधुनापि मराठी भाषायां सन्ति प्रचलित प्रायाणि। प्रतिपश्चन्द्र लेखीव वरदर विष्णु विश्ववंदिता सहस्रनोह स्वेच्छा भद्राः मुद्राय राजते। छत्रपति शिवाजी महाराज की यह संस्कृत भाषा में राजमुद्रा। उनके समय पूरे देश में प्रशासकीय कामकाज फारसी भाषा में हुआ करते थे। ये उनकी महानता का प्रतीक है कि उन्होंने फारसी शब्दों की जगह संस्कृत या संस्कृत मूल शब्दों का प्रयोग शुरू किया। वस्तुतः मुगल साम्राज्य अधिभिरुद्धाम कथमिव राजोन्मुखाम सनातनीम अपि संस्कृतिम संरक्ष्य येन तत्पदं पुनर्गौरवं प्रतिप्रापितं तेन युद्धकलायां परम प्रवीणेन शिवाजिना एव शिक्षिताः सर्वे, यत् प्रबले बिभत्सेप युद्धे सैन्यानां अल्पसंघत्यापि समन्वितदलं शक्नोति निरर्गलं परम प्रभावकं च विजयम् अवाप्तुम् एतत् समुद्घोषपूर्वकम्। त्वत्कण्ठकुण्ड सुसञ्चितं हालाहलं परमाद्भुतं वमतीक्ष्णशस्त्राग्रेषु नो हर हर महादेव। सापेक्ष नीति समन्वितेन शिवाजीवर्येण तु सकलाततायी शक्ति विरुद्धं समग्र युद्धं विधातुं रहस्यक्रमिकं निगूढमपि युद्धं अद्भुतकूटनीति पुरस्सरं बहुधा सम्पादितम्। स्वराज्य संस्थापनार्थाय धर्म संस्थापनार्थाय नैकविध नीतिषु तेन श्रीकृष्णस्यापि नीतिः अनुसृता इति दृश्यते। श्रीकृष्णेन यावत् शक्यं सेनाभिः सह युद्धं परिहृतं, प्रत्युत साक्षात् शत्रुरेव हतः। तथैव शिवाजी महाराजेन अफजल खानः हतः, शास्ता खानः प्रहृतः।
श्रीकृष्णः बहूनि रूपाणि धारयित्वा स्वशत्रून् छलयति स्म, तथैव शिवाजी महाराज अपि। न्यून संख्या युधादि सहकृतमपि औदकं सिंह दुर्गं प्रचंड सुवर्ण दुर्गादिकं च शिवाजी सैन्यदलं संरक्षितवत्। तदीयायाः नौ सैन्य व्यवस्थायास्तु अद्वितीयतां तात्कालिकाः आंग्लेयाः पुर्तगालीयादयः अपि भृशं स्वीकृतवन्तः। न्याय कर विदेशादि व्यवस्थासु अपि संस्कृतस्य प्रभावः तदीये शासनकाले दरी द्रष्टुं शक्यते स्म। किमधिकं मूडीनां अध्यायां कूटलिप्यामपि संस्कृतस्य प्रभावः संस्कृत विद्वद्भिरेव शक्यते समवगन्तुम्। छत्रपति शिवाजी धर्माधारेण न कदाचिदपि कमपि प्रपीडितवान्। तेन तु सेनापत्यादि मुख्य कार्य निर्वहणे नैके उज्बेक तुर्कादयः मुस्लिम जनाः अपि आसन् सुनियोजिताः इति तु अन्यदपि महत्त्वसंभृतं तथ्यान्तरम्। वस्तुतस्तु मुकुटमणिं महाराष्ट्राणां भूषणं भटानां निधिं नीतीनां कुलभवनं कौशलानां पारावारं परमोत्साहिनां धर्माग्रह ग्रहग्रहिलं शिवमिव धृतावतारं छत्रपतिरूपं सनातनैकाधिपतिं वीरं शिवाजीवर्यं प्रत्यहमेव संस्मरेत् प्रत्येकमपि भारतीयम्। नारायणदत्तमिश्र विहितं वार्तावली वृत्तं डीडी न्यूज। सम्यक्। स्वतंत्रता समरस्य वीरभटः ऊर्जस्वी शिवाजी वर्यः स्वोत्कृष्ट कृत्यैः अस्मान् सदैव प्रेरयति, नूनं च प्रेरयेदपि। सत्यं, केचन युद्धकौशलेन, केचन वाक्कौशलेन, केचन च लेखनकौशलेन अस्मान् प्रेरयन्ति एव। तेषु एव मृदु स्वभावः मधुरः संस्कृतकविः राजते डॉक्टर राजकुमार मिश्र वर्यः। वसंतरस पूरिते ही एतस्मिन् मासे संस्कृत सुधाम्बु सेवितेभ्यः अस्मद् दर्शकेभ्यः प्रस्तुयते कविवर्येण सह संपादितः एषः साक्षात्कार विशेषः। सुकवये डॉक्टर राजकुमार मिश्र वर्याय सस्वागतम् वार्तावली कार्यक्रमे, मम नमः। नमो नमः। जी महोदय, मम प्रथमः प्रश्नः तत्र ऋतु सम्बद्धः अस्ति, यतो हि भवान् सुकविः अथ संस्कृत साहित्यं यदस्ति तत्र विषय वैविध्यम् अत्र वयम् आप्नुमः, तर्हि ऋतुमाश्रित्य वस्तुतः बहुभिः कविभिः रचनाः कृताः सन्ति, तर्हि तासु रचनासु विशिष्टां रचनां भवान् स्मरति इदानीम्? आमाम्, अस्माकं संस्कृतसाहित्ये ऋतुकाव्यस्य महती विलक्षणा परम्परा वर्तते। प्रायेण समयैः कविभिः ऋतुविषयकं काव्यं क्रियते एव। कालिदासस्य प्रसिद्धं काव्यं वर्तते ऋतुसंहारम्। एवं सत्यम्। तस्मिंश्चित् ऋतौ एकं पद्यं श्रावयामि, स्मरामि। निपातयन्त्यः परितस्तटद्रुमान् प्रवृद्ध वेगैः सलिलैर निर्मलैः स्त्रियः प्रहष्टा इव जात विभ्रमा प्रयान्ति नद्यस्त्वरितं पयोनिधिम्। अतः वसन्त ऋतुः सम्प्रति प्रचलति, तर्हि वसन्त ऋतुम् आदाय स्मरति भवान् स्वकीयं काव्यम् अथवा नाम केनचित् कविना कृतं काव्यं तथाविधं विशिष्टम्? एकं पद्यं कालिदासस्य प्रस्तौमि, तनु स्वकीयमपि काव्यं प्रस्तौमि। महासपुष्पः सलिलं सपद्मं स्त्रियः सकामः पवनः सुगन्धिः सुखः प्रदोषः दिवसाश्च रम्याः सर्वं प्रिये चारुतरं वसन्ते। इतः परं स्वकीयं काव्यं वसन्तम् अधिकृत्य प्रस्तौमि। शैत्याख्य जाड्य निचयस्य विभेदको यः स्फूर्ति प्रदश्च रसिके सुरति प्रदोपि सौरभ्य वायुजनखे दहरः समन्तात् उल्लासदो हृदयते ऋतुराड् वसन्तः। सम्यक्।
महोदय, वस्तुतः संस्कृत साहित्ये तथा विधानि अपि काव्यानि रचितानि सन्ति यत्र नाम बहु किमपि सम्मिश्रितं भवति, यथा नाम मुगल साम्राज्य काले तथा विधानि अपि काव्यानि आसन् यत्र सम्मिश्रितं काव्यं प्राप्यते, नाम यथा काचित् तत्र कुरंग बाल नयना गुलतोड़ती थी खड़ी, एवं हिंदीभाषायाः पद्यांशः, तदनन्तरं ततः पूर्वं संस्कृतांशः, संस्कृत पद्यांशः। तर्हि तथाभूतं विशिष्टं, यतो हि भवान् साहित्याचार्यः, अतः तथा किमपि विशिष्टं श्लोकं स्मरति अथवा स्वकृतमेव? सम्यक् स्मारितं भवता। मुगल साम्राज्ये अब्दुर रहीम खान खाना उद्यं भ्रूधनुषा कटाक्ष विशिखैहि घायल किया था मुझे, तत्सीदामि सदैव मोह जलधौ हे दिल गुजारी सुकर। एतत् अयमेव भावः तेन प्रकटितः महोदयेन, किञ्चित् परिवर्तन माध्यमेनापि प्रकटितः वर्तते। संस्कृतेपि गलत् जलिका इति श्रूयते, नाम संस्कृतज्ञाः यदा शृण्वन्ति तर्हि नूनं भावविशेषः प्रकटी भूयात् इति विचार्य मया विचिन्तितं यत् तथाविधमपि किमपि यदि श्रावयति भवान्। इदानीं तु गलज्जलिका काव्यम् अत्यन्तं प्रथते, यदि मञ्चे दशकवयः भवन्ति तर्हि तेषु दशकविषु सप्तकवयः प्रायेण गलज्जलिकामेव पठन्ति। अहमपि गजल पारंपरिक छंदसि निर्माणं करोमि एव पद्यानां, गजल विधायामपि काव्यं विदधामि। अहं कामचित गलज्जलिकां पठामि। मुखात् किञ्चिद् वदेत् श्रोतुं प्रिया मे रोसमापन्ना, क्षणं द्रष्टुं प्रसन्नां तां व्यतीतं वर्षतो वर्षम्। समीनः पल्वले स्थातुं क्षमः स्यात् किन्तु हातस्य, समीनः पल्वले स्थातुं क्षमः स्यात् किन्तु हातस्य, जलेषु स्वच्छतां द्रष्टुं, जलेषु स्वच्छतां द्रष्टुं व्यतीतं वर्षतो वर्षम्। एकम् अन्यतमी पदबन्धं श्रुणुमः। कृपया कृपया। कृतं किं किं न लोकेऽस्मिन् मयानन्दाप्तये किन्तु, कृतं किं किं न लोकेऽस्मिन् मयानन्दाप्तये किन्तु, व्यतीतं नैव मे दुःखं, व्यतीतं नैव मे दुःखं, व्यतीतं वर्षतो वर्षम् इति गलज्जलिका काव्यं वर्तते। बहु सम्यक्, बहु सम्यक्। अन्तिमः प्रश्नः मम, यत् प्रथित साहित्य अकादमी पुरस्कारैः भवान् सम्मानितः, नाम पुरस्कारद्वयं साहित्य अकादमी द्वारा भवत्कृते प्रदत्तमस्ति, तत्र विशेषतः बालान् कथमिव प्रेरयति भवान् स्वसंस्कृतसाहित्यसर्जनद्वारा? संस्कृतसाहित्ये बालसाहित्यस्य अत्यन्तम् उपयोगिता वर्तते। यद्यपि बालसाहित्यं संस्कृते भाषान्तरापेक्षया तथा नास्ति स्थिति, तथा साहित्यं न प्रणीयते, किन्तु आमां किन्तु इदानीं तस्य व्याप्तस्य अभावस्य दूरीकरणम् इदानीन्तनैः कविभिः क्रियते। मयापि बालसाहित्यम् एकं पठितं, पुस्तकस्य नाम वर्तते डयते कथम् आकाशे, डयते कथम् आकाशे शीर्षकं वर्तते, अथवा विमानम् अथवा पक्षिणः। जी आमाम्, एतस्य विमानम्, विमानम् आकाशे विमानं लक्ष्यीकृत्य मया एतत् शीर्षकं स्थापितम् आसीत्। तर्हि एकं गीतं प्रस्तौमि अहम्। अस्तु। मम मनसि तदानीन्तनः अयं भावः जागृतः आसीत्, मम गृहस्य छदितः विमानम् उड्डयमानम् आसीत्, विमानम् उड्डयमानं विलोक्य मम मनसि तदानीन्तने काले यदा अहं सप्तम्यां कक्षायाम् अधीयानः आसम्, यः भावः जागृतः आसीत् पश्चात् मया काव्यस्य
विषयीकृतः सः भावः, स एव अनुभवः स्मृतः तदानीम्। आमामाम्, स एव अनुभवः काव्यस्य विषयः जातः। प्रस्तौमि, मातः मातः भूमितला त्रिपालकः पृच्छति मातरं प्रति, मातः मातः भूमितलात्रे डयते कथमाकाशे, इदं विमानं कुतुकं कुर्वत् जनजन मनोनिवासे, आलोके निपतति खलु सूक्ष्मं मत्तो दूरगतं तत् धरामुपरितो वतरत् मातः ब्रूहि बृहत् कियदेतत्। ज्ञानेऽस्मिन् तिष्ठन्ति निर्भयाः कथं यातृणो मातः, ज्ञानेऽस्मिन् तिष्ठन्ति निर्भयाः कथम यात्रिणो मातः, सोऽवश्यं स्यात् कश्चित् वीरः योऽस्य चालको जातः। सम्यक्। बालभावनां पश्यन्तु, इतोपि बालकः किं कथयति, किं पश्यन्तो यान्ति नभस्थान्, किं पश्यन्तो यान्ति नभस्थान् सुरान् तथाप्सरसस्ताः, किं पश्यन्तो यान्ति नभस्थान् सुरान् तथाप्सरसस्ताः, कथय रहस्यं यानगतानां शंका येन निरस्ता, कथय रहस्यं यानगतानां शंका येन निरस्ता। इति काव्यं वर्तते, एते कथमाकाशे इति काव्यस्य। बहु सम्यक्। नाम एतादृशैः एव नाम काव्यैः यत्र भावगाम्भीर्यम् अथवा भावप्रवणता नाम अथवा भावसौन्दर्यं लक्षितं भवति, तेनैव मन्ये बालेषु नाम संस्कृतवर्धनं भवेत् इति भवदीयं लक्ष्यम् अत्र सम्मुखम् आगतम्। महोदय, अत्र वार्तावली कार्यक्रमे भवान् साक्षात्कारं प्रदत्तवन्तः, तत्र साक्षात् आत्मानं पुरस्कृतवन्तः, तदर्थम् अहं वार्तावलीपक्षतः भवत्कृते कार्तज्ञं विभर्मि। नमो नमः। सुन्दर स्वर संभृतः एषः साक्षात्कारः, सुकविः एषः नूनं स्वकृतिभिः चिरकालं यावत् भवेत् स्मरणीयः। सत्यं, समाजः एषः संस्कृतेन भवेत् सम्पोषितः संवर्धितः च। प्रियदर्शकाः, वार्तावली दलम् अपि सम्पोषितम् उत्साहितम् अनुभवति भवत्पत्रैः। प्रियदर्शकाः, अस्माकम् उत्साहवर्धनाय स्वप्रतिक्रियाः प्रेषयन्तु अग्रेपि। एतेन सह एव अस्मदर्थम् आनन्दकारकाः भवन्ति भवद्भिः भवतीभिः च गीतानुवादस्पर्धार्थं क्रियमाणाः सततप्रयासाः। वस्तुतः एतया स्पर्धया वयं परस्परं संवादमेव न साधयामः, अपि तु सम्बन्धान् प्रगाढीकुर्मः। तर्हि पुनः स्मार्यते गीतानुवादस्पर्धानिमित्तं चितं गीतम्। चलते चलते मेरे ये गीत याद रखना, कभी अलविदा ना कहना, कभी अलविदा ना कहना। चलते चलते मेरे ये गीत याद रखना, कभी अलविदा ना कहना, कभी अलविदा ना कहना। सम्यक्। दर्शकाः, एतद् हि गीतं दिनद्वयाभ्यन्तरे अनुद्य प्रेषणीयं भवद्भिः, ततः अग्रिमे अङ्के स्पर्धा विजेतृणां ख्यापयिष्यते। परम् अधुना पुनः बाधते समयः अस्मान्। सत्यं। दर्शकाः, तर्हि उपस्थास्यामः अग्रिमे सप्ताहे पुनः नवीन घटना संवलितं शिवतामयम् अङ्कम् आदाय इति उद्घोषयन्तः, वसन्ते भ्रमणं पथ्यमिति शं करं वचनं संस्मरन्तः संस्मारयन्तः, शिवं च समाराधयन्तः, सर्वेषां हि स्वास्थ्यं शुभतामयम् अभिलषामहे वयम्। नमो नमः। शिव शिवम्।
धोरणी निरुद्ध दुर्धरापति कुछ